शिवं नत्वा हि नागेशेन अनिन्द्या परमालघुः वैयाकरणसिद्धान्त मञ्जूषैषा विरच्यते। इदानीं परमलघु मञ्जूषा, परमलघु मञ्जूषायाम् आकांक्षा विचारः इत्यस्ति। इदानीं स्फोट निरूपणपर्यन्तं समाप्तम्। इदानीम् आकांक्षा, आकांक्षा नाम स्पाट्लाइट ஆன் பண்ணல சார். என்னப்பா? ஸ்பாட்லைட் போடல சார். ओके सर. श्री गुरुभ्यो नमः. परमलघु मंजूषा अत्र आकांक्षा विचारः। अथ शाब्दबोध सहकारी कारणानि आकांक्षा योग्यता आसक्ति तात्पर्याणि। इदानीं शाब्दबोधः, शाब्दबोधः नाम कः इत्युक्ते, शाब्दबोधः नाम कः इति तदर्थमेव बहु विचाराः सन्ति। अहं प्रथमं तावत् सामान्यस्तरादारभ्य अहं वदामि। बोधः नाम ज्ञानं। ज्ञानं तावत् अस्माभिः बहुभिः प्रकारैः ज्ञानं भवति। इदानीं यदा अहं पश्यामि तदानीं ज्ञानं भवति। एतत् पश्यामि तदानीं मम पुरतः बाटिल् अस्ति इति ज्ञानं भवति। तत् ज्ञानं किम् इत्युक्ते प्रत्यक्षं, चाक्षुषप्रत्यक्षम् इति वदन्ति। इदानीं तावत् कश्चन शब्दः श्रूयते मम, तदानीं तत्र कर्मकाराः तावत् परस्परं भाषन्ते इति तावत् जानामि। तत्तावत् श्रोत्रद्वारा तत् ज्ञानम् अहं प्राप्नोमि। एवं ज्ञानप्राप्तिप्रकाराः बहवः सन्ति। तत्र शब्दस्य उच्चारण अनन्तरं यदि किञ्चित् ज्ञानं भवेत् तर्हि तद् ज्ञानं शाब्दम् इति उच्यते। इदानीं भवन्तः सर्वेपि, भवतां सर्वेषामपि किञ्चित् ज्ञानं भवति। केन प्रकारेण इत्युक्ते मम शब्द उच्चारण अनन्तरमेव ज्ञानं भवति। अतः इदानीं तावत् मनसि कस्यचित् अर्थस्य किं प्रतीतिः भवति किल, तस्य कारणं किम् इत्युक्ते शब्दः एव कारणम्। उच्चरितः शब्दः, उच्चरितशब्दः प्रत्यायकः न अनुच्चरितः इति। मम मुखात् यः शब्दः आगतः तत्र भवत् श्रोत्रेण यः शब्दः श्रुतः, श्रवण अनन्तरं श्रुतः सन् सः अर्थः अन्य कञ्चन अर्थं तावत् बोधयति। घटः नास्ति इति अहं वदामि, तर्हि इदानीं घटाभावः इति तादृशज्ञानं भवतां बुद्धौ आगच्छति। तस्य सः शाब्दबोधः इति उच्यते। शाब्दबोधः इत्युक्ते केवलं घटः इति यदा वदामि तदानीमपि बुद्धौ कश्चन अर्थः तावत् स्फुरति। सः शाब्दबोधः इति न उच्यते। इत्युक्ते एकं वाक्यं स्यात्, तस्मिन् वाक्यम् इत्युक्ते तत्र अनेकानि पदानि भवेयुः। एवञ्च मिलित्वा तत्र यानि पदानि सन्ति सर्वैः अपि पदैः मिलित्वा यः बोधः अस्माकं बुद्धौ तावत् मिलित्वा तैः पदैः यः बोधः उत्पाद्यते सः बोधः शाब्दबोधः इत्युच्यते। तादृशशाब्दबोधार्थं मुख्यं कारणम् इत्युक्ते मम मुखात् उच्चरितः किञ्च श्रुतः, श्रुतं वाक्यमेव इत्युक्ते त्वया तत् वाक्यं श्रुतं स्यात्। श्रुतं वाक्यमेव किं जनयेत्, शाब्दबोधं जनयति। परन्तु तत्र सहकारिकारणम् इत्युक्ते सहायककारणम् अथवा अप्रधानकारणं किमपि अस्ति वा इत्युक्ते अस्ति, सन्ति इति वदन्ति वैयाकरणाः। प्रायः तर्कसङ्ग्रहे अपि एतत् पठितं, परन्तु तत्र अन्यथा पठितम्, अत्र अन्यथा कश्चन भेदः अस्ति। एते किं वदन्ति वैयाकरणाः इत्युक्ते शाब्दबोधार्थं 4 सहकारिकारणानि सन्ति इति, 4 कारणानि अपेक्ष्यन्ते इति। एकं तावत् आकाङ्क्षा इति एकं कारणं, योग्यता इति एकं कारणम्, आसक्तिः इति एकं कारणं, तदनन्तरं तात्पर्यम् इति एकं कारणम्। एवञ्च एतत् चतुष्टयमेव शाब्दबोधं प्रति सहकारिकारणानि इति वदन्ति। इदानीम् आकाङ्क्षा नाम का इत्युक्ते पश्यतु, अहं सामान्यतया वदामि। इदानीं
तत्र जलेन सिञ्चति इति भवतु, जलेन सिञ्चति। तत्र जलेन सिञ्चति इति अहं वदामि, मम मुखात् जलेन सिञ्चति इति वाक्यम् आगच्छति, तदनन्तरं जलेन सिञ्चति इति वाक्यशब्दसमुदायं तावत् भवन्तः शृण्वन्ति। तदनन्तरं किं भवति, भवतां सर्वेषां जलं करणत्वेन आश्रित्य सेचनम् इति काचन क्रिया प्रचलति। जलकरणकः सेकः इति भवतां शाब्दबोधः भवति। तर्हि किम् इत्युक्ते, मम मुखात् तावत् जलेन इति पृथक्, सिञ्चति इति पृथक् पदद्वयम् आगतं, परन्तु शाब्दबोधे तावत् उभयोः मेलनं जातं। कथं मेलनम् इत्युक्ते, इदं सिञ्चनम्, अयं सेकः, सिञ्चनं सेकः समानः, अयं सेकः तावत् अस्य सेकस्य जलमेव उपकरणं विद्यते, करणं विद्यते, जलकरणकः सेकः इत्येवं रीत्या मिलित्वा एव बोधः भवति। अयमेव शाब्दबोधः इत्युच्यते। कथं वा उभयोः मेलनं भवति? मया तावत् पृथक् पृथक् एव किल उक्तं, कथं वा मेलनं भवति इति एकः विषयः। इत्युक्ते उभयोः अपि परस्परं मेलनार्थं, मेलनम् इति अन्वयः इति संस्कृतभाषा अन्वयः इति उच्यते मेलनम्। उभयोः अपि मेलनार्थं किं स्यात् इत्युक्ते, काचन योग्यता स्यात्, काचन योग्यता स्यात्। सामान्यतया उक्त्वा तदनन्तरं पङ्क्तिं प्रति अहं गच्छामि। इदानीं पश्यतु, सेचनं सेचनम् इति सेचना काचन क्रिया अस्माकं सर्वेषां लोक अनुभवः अस्ति। यदि सेचनक्रिया कर्तव्या तर्हि अस्माकं समीपे किञ्चित् द्रवद्रव्यं स्यात्, द्रवद्रव्येण एव सेकं कर्तुं शक्नुमः, सिञ्चनं कर्तुं शक्नुमः। पेट्रोल् विद्यते किल, तेन सेचनं कर्तुं शक्नुमः। डीसल् तेन सेचनं कर्तुं शक्नुमः। तैलं तेन सेचनं कर्तुं शक्नुमः। आज्यं तेन सेचनं कर्तुं शक्नुमः। जलं तेन सेचनं कर्तुं शक्नुमः। तर्हि सेचनक्रिया विद्यते किल, तत्र करणत्वेन अन्वेतुं कस्य योग्यता विद्यते इति विचारे क्रियमाणे यत् यत् जलद्रव्यं विद्यते तस्य सर्वस्यापि सेचनक्रियां प्रति करणत्वं घटते इति अस्माकं सिद्ध्यति। अवगतं वा? तर्हि किञ्च सेचन जलं विद्यते किल, तस्य सेचनक्रियया साकम् अन्वययोग्यता विद्यते। सेचनक्रियायाः तावत् जलेन साकम् अन्वेतुं योग्यता विद्यते इति परस्परम् अन्वययोग्यता। इदानीं विवाहे तावत् मेलापकम् इति किञ्चित् प्रकरणं विद्यते, पोरुत्तम् इति वयं वदामः। तत्र वरस्य जन्मकुण्डली अपि वध्वाः जन्मकुण्डल्या साकम् अन्वियात्, तद्वत् वध्वाः जन्मकुण्डली अपि वरस्य जन्मकुण्डल्या साकम् अन्वियात्। यद् परस्परम् अन्वयः स्यात्, अथवा वरः एव वधूम् इच्छति, वधूः तावत् वरं न इच्छति इत्युक्ते विवाहः न भवति। तद्वत् अत्रापि उभयोः अपि पदयोः अथवा उभयोः अपि पदार्थयोः परस्परम् अन्वययोग्यता स्यात्। एकः विषयः। अस्य किं नाम इत्युक्ते योग्यता इति नाम। अस्य किं नाम? योग्यता इति नाम। तत्र इदानीं मया यद् उक्तं तस्य योग्यता इति नाम। तत्र पश्यतु, प्रथमं यदा एकस्मात् पदात् एकं ज्ञानम् अस्माकं भवति तदानीं झटिति अस्माकं मनसि अन्या काचन इच्छा भवेत्। सा च इच्छा तावत् आकाङ्क्षा इत्युच्यते। आकाङ्क्षा इति अत्र सन्दर्भे आकाङ्क्षा इति उच्यते, इच्छा इति न उच्यते। कीदृश आकाङ्क्षा इत्युक्ते, एकं वदामि, सिञ्चति इति अहं वदामि। सिञ्चति इति पदं शृण्वन्ति भवन्तः। तदनन्तरं भवतां सर्वेषां मनसि काचन आकाङ्क्षा जायते, केन सिञ्चति, देवदत्तः केन सिञ्चति इति तावत् आकाङ्क्षा भवति, इच्छा भवति। एतादृशस्य किं नाम इत्युक्ते आकाङ्क्षा इति नाम।
ननु इतोपि अधिकतया यदि वक्तव्यं तर्हि एवं वक्तव्यम् एकं पदं शृणुमः तस्य एकस्य पदस्य अर्थमपि वयं जानीमः तदनन्तरं भवतु घटः इति पदस्य अर्थं तावत् ज्ञातवान् भवतु अहं तावत् तत्र शेतुं गच्छामि शयनं कर्तुं गच्छामि इति न भवति मनसि अन्या काचन जिज्ञासा भवति सिञ्चति इत्युक्ते देवदत्तः केन सिञ्चति इति जिज्ञासा भवति एवं तदेव आकाङ्क्षा इत्युच्यते तत् पङ्क्ति माध्यमेन एव पश्यामः वाक्यसमयग्राहिका आकाङ्क्षा एकं वाक्यं विद्यते यः तावत् प्रयोक्ता विद्यते तेन किञ्चित् वाक्यं प्रयुक्तं प्रयुक्तस्य सम्पूर्णस्य वाक्यस्य अस्मिन्नेव अर्थे एनम् अर्थं बोधयितुमेव इदं सम्पूर्णं वाक्यं प्रयुक्तम् इति विद्यते किल एवञ्च यस्मिन् अर्थे तत् सम्पूर्णं वाक्यं प्रयुक्तं तम् अर्थं ज्ञातुं या उपकरोति सा एव किमित्युच्यते आकाङ्क्षा इत्युच्यते इत्युक्ते देवदत्तः जलेन सिञ्चति इति अहं वदामि इदानीं तावत् सिञ्चति देवदत्तः जलेन सिञ्चति इति त्रीणि सन्ति सिञ्चति इति पदस्य अर्थबोधः जातः तदनन्तरम् ओहो जातम् इति कोऽपि न गच्छति किं चिन्तयति सिञ्चति इति पदस्य अर्थः ज्ञातः परन्तु देवदत्तः इति पदमपि मया श्रुतं जलेन इति पदमपि मया श्रुतम् अनयोः उभयोः अपि सिञ्चति इत्यनेन कथं वा अन्वयः मिलित्वा कथम् अन्वयः इति सम्पूर्णस्य वाक्यस्य कः अर्थः इति ज्ञातुं या अन्या काचन इच्छा भवति सा एव किम् इत्युक्ते आकाङ्क्षा एवञ्च आकाङ्क्षया एव किं भवति वाक्यसमयज्ञानं भवति वाक्यसमयज्ञानम् इत्युक्ते वाक्यार्थज्ञानम् इत्येव स्वीकुर्वन्तु वाक्यार्थज्ञानं तावत् क्रमेण भवति झटिति न भवति क्रमेण भवति तद्वदति वाक्यसमयग्राहिका आकाङ्क्षा ननु तस्य पुनरपि विवरणं करोति इत्युक्ते सः वदति सा च एकपदार्थज्ञाने सति तदर्थान्वययोग्यार्थस्य यत् ज्ञानं तद्विषय इच्छा अस्य अन्वयी अर्थः कः इत्येवं रूपा पुरुषनिष्ठा इत्युक्ते देवदत्तः जलेन सिञ्चति इति पदत्रयघटितम् एकं वाक्यं तत्र सिञ्चति इति पदस्य अर्थं तावत् वयं जानीमः अर्थज्ञान अनन्तरं ननु सिञ्चति इत्युक्ते सेचनक्रिया इति जानामि सेचनक्रियया साकम् अन्वेतुं योग्यः अन्यः कर्ता कः सिञ्चति इति सेचनक्रियया साकम् अन्वेतुं योग्यम् अन्यत् कारणं किम् इति तादृशज्ञानं विद्यते किल तादृशज्ञानम् उत्पादयितुं काचन इच्छा भवति तत् ज्ञातुमिच्छा जिज्ञासायै एवञ्च अस्य अन्वयी अर्थः कः अस्य इत्युक्ते वाक्ये विद्यमानानां बहूनां पदानां मध्ये एकस्य पदस्य अर्थज्ञाने जाते तादृश अर्थेन सेचनरूपेण अर्थेन अन्वयी अन्वेतुं योग्यः अन्यः कर्तृरूपः अर्थः कः इति ज्ञातुम् इच्छा भवति किल सा एव इच्छा किमित्युच्यते आकाङ्क्षा इत्युच्यते सा च एकपदार्थज्ञाने सति तदर्थ अन्वययोग्यार्थस्य सेचनक्रियया अन्वेतुं योग्यः यः अन्यः अर्थः तस्य अर्थस्य यत् ज्ञानं तादृश अर्थविषयकं यत् ज्ञानं तद्विषय इच्छा इत्युक्ते ज्ञानविषयक इच्छा इति जिज्ञासा उच्यते एवञ्च सा एव आकाङ्क्षायाः स्वरूपं पुनः कथं भवति इत्युक्ते अस्य अन्वयी अर्थः कः सेचनक्रियया अन्वययोग्यः अन्यः अर्थः कः इत्येवं रूपा सा जिज्ञासा भवति सा जिज्ञासा इत्युक्ते ज्ञातुमिच्छा कुत्र भवति इत्युक्ते मनुष्ये एव भवति
पुरुषनिष्ठा एव इत्युक्ते कस्मिन् मनुष्ये यः श्रोता विद्यते श्रोता इत्युक्ते वक्त्रा मया किम् उक्तं देवदत्तः जलेन सिञ्चति इति सम्पूर्णतया अहं न उक्तवान् सिञ्चति इत्येव उक्तवान् एकस्य वाक्यस्य एकदेशः सिञ्चति इति उक्तवान् तदानीं भवन्तः शृण्वन्ति श्रवणानन्तरं सर् सिञ्चति इति भवता उक्तं कः सिञ्चति इति न उक्तम् इति भवद्भिः पृच्छ्यते तदनन्तरम् अहं किं वदामि देवदत्तः इति वदामि पुनः किं भवति भवतां सर्वेषां सर् देवदत्तः सिञ्चति इति भवता उक्तं परन्तु केन सिञ्चति इति न उक्तं केन सर् इति भवन्तः मां पृच्छन्ति तदानीम् अहं जलेन इति वदामि तर्हि एकस्मिन् वाक्ये एकदेश एकपदार्थज्ञाने जाते अस्य अन्वयी अर्थः अन्यः कः इत्येवं रूपा कुत्र पुरुषनिष्ठा पुरुषः नाम यः श्रोता विद्यते श्रोत्रपुरुषनिष्ठा एव आकांक्षा आकांक्षा कुत्र अस्ति मनुष्ये एव श्रोतृनिष्ठा एव आकांक्षा वाक्यनिष्ठा नास्ति वयं किं वदामः इत्युक्ते देवदत्तः जलेन सिञ्चति इत्युक्ते सिञ्चति इति पदं तावत् देवदत्तः इति पदम् आकाङ्क्षते देवदत्तः इति पदं तावत् सिञ्चति पदम् आकाङ्क्षते इति वयं वदामः पदस्य तावत् पदान्तरस्य आकाङ्क्षा पदे न भवति पदस्य न भवति पुरुषस्य एव भवति इति पुरुषनिष्ठा एव आकाङ्क्षा तर्हि यदि पुरुषनिष्ठा आकाङ्क्षा तर्हि वयं किं वदामः सेचनरूपस्य अर्थस्य देवदत्तरूप कर्तृ आकाङ्क्षा विद्यते इति एकः अर्थः अन्यम् अर्थम् आकाङ्क्षते इति वयं वदामः किल तत् कथम् इति पृच्छति ननु पुरुषनिष्ठा आकाङ्क्षा विद्यते किल तस्याः आकाङ्क्षायाः विषयः अस्ति कः इत्युक्ते सेचनक्रिया तावत् विषयः अस्ति इत्युक्ते एवञ्च इच्छायाः तावत् विषये आरोपः विषयरूपे अर्थे आरोपः आरोपवादः एव वस्तुतः सेचनक्रिया तावत् पुरुषं न आकाङ्क्षते पुरुषः अपि काञ्चन क्रियां नाकाङ्क्षते आकाङ्क्षा सर्वत्र श्रोत्रपुरुषनिष्ठा एव तत्र विषये आरोप्यते भवतु विषये आरोप्यते इत्युक्ते अर्थे आरोप्यते केचन किं वदन्ति इदं पदं साकाङ्क्षं सिञ्चति इति पदं तावत् कर्तृपदम् आकाङ्क्षते अतः साकाङ्क्षं पदम् अथवा देवदत्तः इति पदं तावत् सिञ्चति पदम् आकाङ्क्षते साकाङ्क्षं पदम् इति वदन्ति किल तत् कथम् इति पृच्छति तदपि वदति तादृश अर्थस्य सेचनक्रियायाः वाचकः कः अस्ति सिञ्चति इति पदम् इति कारणात् अर्थनिष्ठ आकाङ्क्षायाः तावत् वाचके आरोपः आरोपं कृत्वा वयं किं वदामः पदं साकाङ्क्षम् इति वदामः तथापि तस्याः स्वविषये अर्थः अर्थे आरोपः अयम् अर्थः अर्थान्तरम् आकाङ्क्षति इति व्यवहारात् तथापि लोकव्यवहारः अस्ति अयमर्थः अर्थान्तरम् आकाङ्क्षति इति इदमेव अभिधान अपर्यवसानम् इत्युच्यते आकाङ्क्षायाः अन्यत् नाम किम् इत्युक्ते अभिधान अपर्यवसानम् अभिधान अपर्यवसानं नाम यत् वक्तुम् आरब्धं तत् न समाप्तं நீ என்ன சொல்ல வந்தையோ அது முழுசா சொல்லலையே சார் அப்படின்றான் அதான் அபிதான அபர்யவசானம் அப்ப அபிதான அபர்யவசானம்ன்றது எப்ப தெரியுதுன்னார் ஆகாங்ஷா இருந்தாதான் அபிதான அபர்யவசானம் தெரியுது அப்ப அபிதான அபர்யவசானத்தையும் ஆகாங்ஷத்தையும் ஒண்ணுன்னு வச்சுக்கோ इति एतावत् पर्यन्तं सः पाठयति अनन्तरं पश्यामः श्री गुरुभ्यो नमः